सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। अष्टमं दशकं श्रीमद्भागवतस्य तृतीयस्कन्धपरिच्छेदः। प्रथमः श्लोकः। एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्मा ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम्। पदच्छेदः। एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे हि आदिमे लब्धजन्मा ब्रह्मा भूयः त्वत्तः एव आप्य वेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम्। अन्वयः। प्राकृतप्रक्षयान्ते आदिमे हि ब्राह्मे कल्पे एवं तावत् लब्धजन्मा ब्रह्मा भूयः त्वत्तः एव वेदानाप्य पूर्वकल्पोपमानां सृष्टिं चक्रे। नैमित्तिकप्रलयः, नाभिकमलात् ब्रह्मणः आविर्भावः इत्यादयः विषयाः उच्यन्ते अस्मिन् दशके। सप्तमे दशके ब्रह्मदेवस्य तपः, वैकुण्ठदर्शनं, भगवदनुग्रहं च वयं ज्ञातवन्तः। एवं भगवतः लब्धवरस्य ब्रह्मणः ब्राह्मकल्पादारभ्य अर्थात् प्रथमदिनादारभ्य पाद्मकल्प अर्वाचीनरात्रिपर्यन्तानि संक्षेपेण वर्णयितुम् आरभते। ब्रह्मा सृष्टिं चक्रे, ब्रह्मदेवः सृष्टिम् अकरोत्। कदा, कथं, कीदृशीम् इति सर्वं वयं जानीमः। प्राकृतप्रक्षयान्ते, प्राकृतप्रक्षयस्य अन्ते, प्राकृतप्रलयान्ते, महाप्रलयस्य अवसाने सति, आदिमे हि ब्राह्मे कल्पे, आदिमे आद्ये हि ब्राह्मे कल्पे, इदानीन्तनस्य ब्रह्मणः आद्य दिनारम्भे, प्रलयानन्तरम् आद्यं दिनं, तस्मिन् दिने ब्राह्मण दिनं कल्पः इति उच्यते। शब्दब्रह्माख्यस्य इदानीन्तनस्य ब्रह्मणः आदि दिनारम्भे प्रथमे दिने एवं उक्तप्रकारेण त्वत्तः एव विष्णोः इति तावत् प्रथमं लब्धजन्मा, लब्धं जन्म, जननं येन सह लब्धजन्मा, जातः सन् इत्यर्थः। लब्धजन्मा ब्रह्मा भूयः पुनः त्वत्तः एव वेदानाप्य, त्वत्तः एव भगवतः विष्णोः एव न अन्यस्मात् इति भावः। अन्यस्य तदानीम् अभावात् भगवतः एव वेदान् आप्य, ऋग्यजुस्साम अथर्वाख्यान् चतुरो निगमान्, ऋगादीन् वेदान् आप्य लब्ध्वा, आपूर्वात् आप्ल धातोः ल्यप् प्रत्ययः आप्य पूर्वकल्पोपमानां सृष्टिं चक्रे। पूर्वकल्पोपमानां, पूर्वकल्पः, उपमानं यस्याः तां पूर्वकल्पसदृशीं सृष्टिं चक्रे। आचार्याः महाभारत उक्तिं सूचयन्ति। यथा ऋतुषु ऋतुलिङ्गानि एकरूपाणि तथा प्रतिकल्पं सृष्टिसाम्यमिति महाभारते उक्तिः। अर्थात् पूर्वस्मिन् कल्पे वसंत ऋतुः कीदृशः आसीत् तथैव एतस्मिन् कल्पे अपि द्रुमाः, सुपुष्पाः,
सलिलं सपद्मं पवनः सुगन्धिः सुखाः प्रदोषाः दिवसाश्च रम्याः इति कालिदासवर्णनवत् समानरीत्या उत्तरोत्तरेषु कल्पेषु पूर्वपूर्वकल्पसमानां सृष्टिं बहुशः असौ विधिः कृतवान् इत्यर्थः। सृष्टिं चक्रे पूर्वकल्पोपमानां सृष्टिं चक्रे कृतवान्। डुकृञ्करणे इत्यस्मात् लिट्लकारे आत्मनेपदे प्रथमपुरुषे एकवचनं रूपम्। इदं श्रुतिवाक्यमपि आचार्याः वदन्ति। सूर्याचन्द्रमसौ धाता यथा पूर्वमकल्पयत् दिवं च पृथिवीं च अन्तरिक्षमथो स्वः इति। अस्मिन् श्लोके शालिनी वृत्तं भवति। अष्टमे दशके अन्यानि वृत्तानि अपि सन्ति। महाप्रलयस्य अवसाने ब्राह्मे कल्पे आद्य दिनारम्भे प्रथमं जातः ब्रह्मा पुनः भगवतः विष्णोः एव ऋग्यजुस्साम अथर्वाख्यान् चतुरो वेदान् लब्ध्वा पूर्वकल्पसदृशीं सृष्टिं चक्रे। एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्य आदिमे लब्धजन्मा ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।